ஸ்ரீமன்னாராயணியம் தசகம் 5 விராட் புருஷ உற்பத்திஹி விராட் புருஷனின் தோற்றம். வியக்தாவ்யக்தமிதம் ந கிஞ்சிதபவத் பிராக்ப்ராக்ருத பிரக்ஷயே மாயாயாம் குணசாம்ய ருத்த விக்ருதௌ த்வய்யா கதாயாம் லயம் நோ மிருத்யுஷ்ச ததாமிருதஞ்ச சமபூன்னாக்னூன ராத்ரே ஸ்திதிஹி தத்ரைகஸ்த்வமசிஷ்யதா கில பரானந்த प्रकाशात्मना कालः कर्म गुणाश्च जीवनिवहा विश्वं च कार्यं विभो चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनतामाययुः तेषान्नैव वदन्त्य सत्त्वमयि भो शक्त्यात्मना तिष्ठतां नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः एवं च द्विपरार्धकालविगता वीक्षांसि सृक्षात्मिकां बिभ्राणे त्वयि चक्षुभे त्रिभुवनि भावाय माया स्वयं मायातः खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुस्तस्य सहायक्रियां माया सन्निहितो प्रविष्ट वपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिता च भवता संचोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजत् योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानः स्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमित्युद्बोधनिष्पादकः चक्रेऽस्मिन् सविकल्पबोधकमहत्तत्त्वं महान् कल्वसौ सम्पुष्टं त्रिगुणैस्तमोति बहुलं विष्णो भवत्प्रेरणात् सोऽहं च त्रिगुणक्रमात् त्रिविधतामासाद्य वैकारिको भूयस्तैजसतामसाविति भवन्नाद्येन सत्त्वात्मना देवानिन्द्रियमाणिनो कृतदिशा वातार्कपाश्यश्विनो वह्नीन्द्राच्युतमित्रकान् विदुविदि श्रीरुद्रशारीरकान् भूमन्मानसबुद्ध्यहङ्कृतिमिलच्चित् ताक्यवृत्त्यन्वितं तच्चान्तःकरणं विभो तव बलात् सत्त्वांश एवासृजत् जातस्तैजसतो दशेन्द्रियगणस्तत्तामसांशात् पुनः तन्मात्रं नभसो मरुत्पुरपति शब्दो जनित्वद्बलात् शब्दाद् व्योम ततः ससर्जित विभो स्पर्शं ततो मारुतं तस्मात् रूपमतो महोतचरसं तोयं च गन्धं महीम् एवं माधव पूर्वकलनात् आद्याद्यधर्मान्वितं भूतग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात् एते भूतगणास्ततेन्द्रियगणा देवाश्च जाताः पृथक् नोषे कुर्भुवनाण्डनिर्मितविधौ देवैरमीभिस्तदा त्वं नानाविधसूक्तिभिर्नुतगुणस्तत्त्वान्यमून्याविशन् चेष्टाशक्तिमुदीर्य तानि घटयन् हैरण्यमण्डं व्यदाह अण्डं तत्खलु पूर्वसृष्टसलिले तिष्ठत्सहस्रं समाः निर्बिन्दन्न कृताश्चतुर्दश जगत् रूपं विराडाह्वयं साहस्रैः करपादमूर्धनिवहैर्निःशेषजीवात्मको निर्भातोऽसि मरुत्पुराधिपसमां त्रायस्व सर्वामयात् श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।